वरिष्ठाचार्याः परमसम्माननीयाः मम गुरवः आचार्याः प्रोफेसर हरेकृष्ण सत्पथी महाभागाः तेषां कृते मम प्रणमाञ्जलिम् अर्पयामि, विनिवेदयामि, समर्पयामि। पुनश्च अपरस्मिन् जे अस्य कार्यक्रमस्य स्वागत भाषणार्थं कृतवन्तः ते भवन्ति श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य साहित्य विभागस्य अध्यक्षचराः वरिष्ठाचार्याः प्रोफेसर प्रमोद चंद्र मिश्र महाभागाः तेषां कृतेपि प्रणमाञ्जलिं विनिवेदयामि। अस्य कार्यक्रमस्य संयोजकरूपेण ये अत्र समागताः आचार्याः प्रशांत कुमार महाला महाभागाः तेषां कृतेपि सश्रद्धं सविनयं प्रणमाञ्जलिम् अर्पयामि। पुनश्च अस्य कार्यक्रमस्य समन्वयक महाभागाः श्री राधा माधव आदर्श संस्कृत महाविद्यालयस्य अध्यक्षपादाः गुरुपादाः डॉक्टर बुद्धेश्वर षडंगी महाभागाः तेषां कृतेपि प्रणमाञ्जलिम् अर्पयामि। पुनश्च अपरस्मिन् जे अस्मिन् पटले जे समागताः सन्ति आचार्याः वरिष्ठाचार्याः ज्येष्ठाः श्रेष्ठाः सर्वेषां कृते प्रणमाञ्जलिम् अर्पयामि। अद्य विषयः यतो धर्म ततो जयः इति विषयमस्ति। यदि धर्म नास्ति तर्हि जयः अपि नास्ति। अतएव धर्मस्य एव तत्र अवश्यमेव धर्म एव अवश्यमेव यदि वयं सम्यक् कर्म कुर्मः तर्हि अवश्यमेव धर्मम् आगच्छति। इदानीम् अपरोषय वेदयं भारतीय धर्मस्य मूलाधार भवति। अस्माकं प्रायतः सर्वे जानन्ति यथा अस्माकं गुरुपादैः प्रमोद चंद्र मिश्र महाभागैते इदानीम् अस्माकं सदाशिव परिसरस्य मूल आचार्याः पंडित कुलमणि मिश्र महोदयाः महाभागाः तेषां मतानुसारं ते प्रतिपादितं धर्मस्य लक्षणं प्रतिपादितं यत् अस्माकं गुरुपादैः पंडित कुलमणि मिश्र महाभागे धर्मशास्त्रस्य लक्षणमेव प्रतिपादितं यत् धर्मशास्त्रं नाम सकल शास्त्रं पुरस्कृतं निखिललोक सुरक्षकं कृत्याकृत्य प्रतिपादकत्वेन नित्य नियत उपादेयं साक्षात् वेदार्थानाम् आपगत्वेन वेदवत् प्रमाणं तपस्वध्याय पूत चरित्राणां यम नियम अनुष्ठानयतानां सकल संस्कार संस्कृतानां आत्मगुण विद्युत्तितान्तकरणं ब्रह्मादि स्तंभ पर्यप्त सकल भूत हितकांक्षीणां रागद्वेष रहितानां मनु गौतम वशिष्ठादि महर्षिणां नित्य स्वाध्याय पूत कंठ उद्गीर्ण एव सर्वजन ग्रहणीयं गुणिगणं समादरणीयं प्राचीनतमं शास्त्रम् इति धर्मशास्त्रम् इति अस्माकं गुरुपादैः पंडित कुलमणि मिश्र महाभागैः स्पष्टमेव प्रतिपादितम्। पुनश्च अस्मिन् प्रसंगे
दिवंगतानाम् आचार्याणाम् दिवंगतः आचार्याः मदीय गुरु महाभागेन श्रीमता डॉक्टर प्रोफेसर किशोरचंद्र महापात्रेण तत्र लिखितं यत् सकल शास्त्र ललाम भूतत्वेन वेदानाम् आपकत्वेन पुरुषाणाम् आपद्यत्वेन मुनिप्रणीतत्वेन मुख्य पुरुषार्थस्य धर्मस्य प्रतिपादकमिदं शास्त्रं धर्मशास्त्रम्। अतएव इमे अस्माकं धर्मशास्त्रस्य मूर्धन्यभूताः आचार्याः तेषां मतानुसारमपि धर्मशास्त्रस्य ते स्पष्टतया अत्र प्रतिपादितम्। अस्माकं पवित्रस्मिन् भारतवर्षे बहूनि शास्त्राणि परिदृश्यन्ते। शास्त्रेषु धर्मशास्त्रम् अन्यतमम्। तथा धर्मशास्त्रस्यापि प्रमाणमपि वर्तते। केचन कथयन्ति यदि वयं व्याकरणं पठामः तर्हि सूत्रज्ञानं कारक विभक्ति ज्ञानम् आगच्छति। यदि साहित्यशास्त्र पठामः तर्हि रसज्ञानं गुण छंद ज्ञानम् आगच्छति। यदि दर्शनशास्त्र पठामः तर्हि आत्मतत्व ज्ञानम् आगच्छति। धर्मशास्त्र अध्ययनेन यदि वयं धर्मशास्त्र अध्ययनं कुर्मः तर्हि किम् आगच्छति? तदर्थमेव याज्ञवल्क्येन स्वकीय याज्ञवल्क्य स्मृतौ स्पष्ट शिक्षयेत् इत्यत्र अस्यैव शास्त्रस्य अध्ययनमेव परम उद्देश्यं भवति, परम कर्तव्यं भवति। यदि अस्माकं गुरुपादैः हरे कृष्ण सत्पति महाभागाः ते यथा आचरणं वयं यदि न कुर्मः, नियम पालनं कर्तव्यम् अनुशासनं संस्कारः यदि वयं पालनं न कुर्मः तर्हि जयः न भवति। अतः प्रमाणं यथा याज्ञवल्क्येन निरूपितानि स्मृतौ एव प्रतिपादितं चतुर्दश विद्यानि कानि कानि चतुर्दश विद्यानि स्थानानि स्थानानि विद्यानां धर्मस्य च चतुर्दश। विद्यासु धर्मशास्त्र अन्यतमं विद्या। यदि विद्यानां मौलिकत्वं प्रामाण्यत्वं न भवति तर्हि विचार्यते सर्वेभ्यः शास्त्रेभ्यः वेदानामेव प्राधान्यं प्राथम्यं प्रामाणिकत्वम् इति भवति इति नास्ति इति संशयः। यतहि सर्वासां विद्यानां मूलभूत एव वेदः। अतएव वेदेभ्य एव सर्वशास्त्रम् उद्भूतम्। अतएव वयं यदि चर्चा कुर्मः तर्हि धर्मस्य मूलः वेद एव। यथा श्रुति इति कथनेन वेद इति उच्यते, स्मृति इति कथनेन धर्मशास्त्र इति उच्यते। श्रुतिस्तु वेद विज्ञेयो धर्मशास्त्रं तु वही स्मृति इति मनु वचनानुसारं श्रुति इति कथनेन वेदः, स्मृति इति कथनेन धर्मशास्त्रम्। अतएव अस्माकं भारतदेशे बहुविधानि शास्त्राणि परिदृश्यन्ते। अतएव
अस्माकं यदा धर्मस्य मूल वेद एव अस्यैव धर्मस्य निर्वचनं कथं भवति। ऋग्वेदे केषुचित् स्थलेषु धर्म शब्दस्य पुल्लिंग दृश्यते, कुत्रचित् धर्म शब्दस्य नपुंसकलिंग अपि व्यवहार दृश्यते। तर्हि तत्रापि अपूर्वस्य अर्थः व्यवहृतः अस्ति। यथा छान्दोग्य उपनिषदि वदति धर्मस्य परः नाम गृहस्थ धर्मः, धर्मस्य परः नाम यज्ञः, धर्मस्य परः नाम भवति अध्ययनं, धर्मस्य नाम दानं, धर्मस्य परः नाम ब्रह्मचर्यम्। पुनः ऐतरीय ब्राह्मण अपि धर्म शब्दः सकल धारण धार्मिक क्रियाः। यदि ऋग्वेदे धर्मस्य अर्थ भवति नियम व्यवस्था आधारः, एवं प्रकारेण धर्म शब्दस्य यदि वयम् अमरकोश पश्यामः तर्हि धर्म शब्दस्य पर्यायवाची शब्दः भवति। यथा धर्म शब्दस्य अर्थ भवति पुण्यं, श्रेयः, वृषः, वृषः इति शब्द अमरकोशः तत्र दृश्यते। अतएव शास्त्र विहित क्रिया साध्य गुणस्य नाम भवति धर्मः। तदन एवं प्रकारेण तत्र धर्म यथा आचार परमो धर्मः, महाभारते अहिंसा परमो धर्मः, योगासार यथा भवति प्राणायाम ध्यान धारण प्रत्याहार प्रवृत्तयः पंचदश धर्माः प्रतिपादिताः। एवं प्रकारेण धर्मस्य अर्थ अस्माकं वयं यदि धर्मस्य अर्थ भवति मानव जीवनस्य अधिकारः, मानव जीवनस्य अधिकारः, कर्तव्यम्, अनुशासनम्, आचरणं धर्मस्य अर्थत्वेन बुध्यते। एवं प्रकारेण यदा तैतरीय ब्राह्मणे पठनानन्तरं गुरुमाध्यमेन सत्यं वद धर्मं चर इत्यादि शिक्षा प्रदीयते, तदेव धर्म शब्दस्य प्रयोगः निश्चीयते। धर्मस्य पुनश्च यदा वयं धर्मस्य लक्षणं चर्चा कुर्मः तर्हि अस्माकं भगवतः मनुनाः धर्मस्य लक्षणं प्रतिपादितम्। विद्वद्भिः सवितः सद्भिः नित्यं देशरागिभिः हृदयेन अभ्यनुज्ञातो यो धर्म तं निबोधतः। धर्मस्य सामान्य लक्षणं विद्वद्भिः एव सवितः धर्म इति, तथा हृदयेन अभ्यनुज्ञात अनाभिमुख्येन अनुकूल्येन श्रेयः साधनत्वेन वा परंपराया अनुपरंपराया ज्ञातो यः सः धर्म इति कथ्यते। तदर्थमेव तेन वेदो धर्ममूलम् इति प्रतिपाद्यते। वेदानाम् आपकत्वेन स्मृत्याचार आत्मतुष्ट्यादीनां धर्मे प्रामाण्यं स्वीक्रियते। एवं प्रकारेण अस्मिन् प्रसंगे अस्माकं धर्मशास्त्रे बहवः स्मृतिकाराः, सूत्रकाराः, भाष्यकाराः, निबन्धकाराः स्वस्वमतं प्रतिपादितवन्तः। अस्माकं सूत्रकारेषु गौतम धर्म सूत्रकारः, सूत्रकारेषु महर्षि गौतमः, तेषां मतानुसारम् ओं वेदो धर्ममूलं प्रथममेव
सूत्रमेव प्रतिपादितम्। ओम वेदो धर्ममूलम तदबीदां च स्मृतिशीले गौतम धर्म सूत्रे प्रथम सूत्रमेव महर्षि गौतमेन तत्र लिखितम्। ओम वेदो धर्ममूलम तदबीदां च स्मृतिशीले। एवं प्रकारेण तत्र वैशेषिक शास्त्र मर्मज्ञः कणाद महर्षि कणाद मतानुसारं यत् अभ्युदयानिः श्रेयस सिद्धिः तद्धर्मः शुभकर्मण्य अभ्युदय हेतु संबलितः पुण्यकर्म संपादनस्य पूर्वाख्यो यः आत्मगुणः स एव धर्मः। एवं प्रकारेण अथात पुरुषः निःश्रेयसाथ धर्म जिज्ञासा इति प्रकटितम्। पूर्व मीमांसा सूत्रकारेण महर्षि जैमिनिना चोदना लक्षणो अर्थो धर्मः विहितम्। चोदना नाम क्रियाया प्रवर्तकं वचनं तया लक्षितो यो अर्थः स एव धर्मः। यथा अग्निहोत्रं जुह्वति इति वेदवाक्ये अग्निहोत्र नामधेयं कर्मं कर्तु प्रचोदयति वाक्यम् इदं कर्तारम्। तत्र वेदोक्ताः शब्दा एव प्रचोदकाः। तैः प्रचोदितः कर्ता अग्निहोत्र कर्मणि प्रवर्तते। अतः अग्निहोत्रं कर्तुः धर्मः इति मीमांसा परिभाषायां कृष्णयोजनः प्रतिपादितम्। वेदबोधित इष्ट साधनतको धर्मः इति। एवं प्रकारेण सर्वेषां केचन स्मृतिकाराः सूत्रकाराः स्वस्व मतानुसारं धर्मस्य लक्षणं प्रतिपादितम्। पुनश्च यदि वयम् उभयोः श्रुति स्मृति सदाचार आत्मतुष्टि धर्मस्य चत्वारि प्रमाणानि भवन्ति। श्रुति नाम वेदः। यदा वयं धर्मस्य लक्षणम् अनन्तरं यदा पुनः तदनन्तरं धर्मस्य प्रमाणं विचार कुर्मः तर्हि धर्मस्य चत्वारि प्रमाणानि भवन्ति। तानि यथा स्मृति श्रुतिः स्मृतिः सदाचारः आत्मतुष्टिः इति चत्वारि प्रमाणानि भवन्ति। श्रुति नाम वेदः श्रुतिस्तु वेदविज्ञैः स्मृति नाम धर्मशास्त्रम् धर्मशास्त्रं तु वै स्मृति। एवं श्रुति स्मृति पुनः सदाचार सदाचार नाम सद्जनानाम् आचार सदाचार। सताम् अर्थात् शिष्टानाम् आचार सदाचारः। वेद स्मृति यदा आचरण भावे आत्मतुष्टि एव धर्मे प्रमाणं भवति। अंतिम धर्मस्य प्रमाणं भवति आत्मतुष्टि। श्रुति स्मृति सदाचार भावे अंतिम भवति आत्मतुष्टि। आत्मतुष्टि अपि धर्मस्य प्रमाणं भवति। यदा मनुना उक्तं वेद अखितो वेद अखिलो धर्ममूलं शील च तद्विदाम् आचारश्चैव साधूनाम् आत्मना तुष्टिरेव च। वेद अखिलो धर्ममूलं स्मृतिशीले च तद्विदाम्। वेद एव धर्मे प्रथम प्रमाणम्। तदर्थमेव महर्षि गौतमेन वेदो धर्ममूलम् इति प्रतिपादितम्। आपस्तम्भ धर्मसूत्रानुसारम् धर्मज्ञ समयाः प्रमाणं वेदाश्च इत्यत्र ये खलु धर्मज्ञः ये च वेद धर्म ये च वेद मर्मज्ञाः तेषाम् आचार वेदाश्च धर्मे प्रमाणं भवति। अतएव
एवं प्रकारेण शिष्टाचार धर्मे प्रमाणमिति तत्र प्रतिपादितम्। धर्मस्य मूल प्रमाणं श्रुति, तदनन्तरं स्मृति। यदा श्रुति स्मृतियोः विरोधे श्रुति एव प्राधान्यं भवति, प्रामाणितं भवति। यतोहि वेदो अखिलो धर्म मूलम, वेद एव धर्मे मूल प्रमाणम्। यदा श्रुतियोर्मध्ये श्रुति स्मृतियोर्मध्ये श्रुति एव गरीयसी, यदि द्वयोः श्रुत्योः मध्ये, द्वयोः धर्मशास्त्रयोः मध्ये, द्वयोः आचरयोः मध्ये यदि विरोधो जायते तदा विकल्प व्यवस्था गृह्यते। यदा द्वयोः श्रुतयोर्मध्ये, द्वयोः धर्मशास्त्रयोर्मध्ये, द्वयोः आचरयोः मध्ये यदि विरोधः जायते, विरोधाचरणं भवति, तर्हि तदा विकल्प व्यवस्था गृह्यते। विकल्प इति कथनेन यत्र विरोधः आगच्छति। श्रुति द्वैधं तु यत्र स्यात् तत्र द्वाभ्यापि धर्मो मनुना स्मृतौ तुल्य बल विरोधेन विकल्प आगच्छति। यत्र समान आगच्छति तत्र तुल्य बल विरोधेन विकल्प व्यवस्था भवति। केचन वदन्ति भगवत मनुमतानुसारं ते उपनयन संस्कार कदा कर्तुं शक्यते इति मनु किं वदति, पुनश्च याज्ञवल्क्येन किं वदति, पुनश्च पराशर अस्मिन् विषये किं वदति। यदि वयं सर्वमेव पश्यामः तर्हि कस्य वचनं वयं पालनं कुर्मः। अतएव तत्र विकल्प व्यवस्था आगच्छति। तुल्य बल विरोधेन विकल्पः विरोधाभावः भवति। अतएव तुल्य बल विरोधया विकल्प अनुष्ठान विधानेन विरोधः भावः। श्रुति वदति यत्र तुल्य बल विरोध विकल्पः, श्रुति वदति उदिते जुहति अनुदीते जुहति, अर्थात सूर्यस्य उदय काले यज्ञः क्रियताम्, सूर्यस्य अनुदीत काले यज्ञः क्रियताम् इति एकस्यां श्रुतौ परस्पर विरोधो वचन द्वये लब्धे तत्र विकल्प व्यवस्था ग्रहणीया। श्रुति कथयति इन समये व्यवस्था, स्मृति कथयति वदति गर्भाष्टमी अष्टमे वा वब्दे ब्राह्मणस्य उपनयनं गर्भाद अष्टम वर्षे अथवा जननात् अष्टम वर्षे कर्तुं शक्यते। तत्र विकल्प व्यवस्था अस्मिन् समये विकल्प व्यवस्था आगच्छति। पुनः आत्मतुष्टि एव प्रमाणम् इति तत्र भवति। कश्चन अत्र मीमांसाः यदा श्रुति स्मृतियोर्मध्ये, श्रुति स्मृतियोर्विरुद्धे, स्मृत्याचार विरुद्धे स्मृति श्रुति स्मृति आचारणं दुर्बल्यात् श्रुतिः स्मृतिं स्मृति आचारं च क्रमेण बाधते। श्रुति वचनं स्मृति वचनयोर्विरुद्धे विरोधाधिकरणं न्यायेन विरोधा श्रुतेः प्राबल्यं प्रदर्शितं माधवाचार्येण प्रतिपादितम्। माधवाचार्येण श्रुतेः प्राबल्यं प्रदर्शितम्। एवं माधवाचार्येण यथा औदुम्बरी वेष्टिनीया सर्वतेषा स्मृति इति अमीति वेति संदेहे इति स्यादष्टकादिव औदुम्बरीं स्पृशन् गायते इति प्रत्यक्ष वेदतः विरोधान मूल वेदस्य अनुमानात्मानतः। अत्र अयम् अभिप्रायः यत् चयन प्रकरणे उत्तर वेद्याम् उपरि कश्चन स्वदमण्डप निर्मीयते, तदुपरि काचन औदुम्बरी शाखा स्तम्भत्वेन निखता भवति। ताश्च शाखामुद्दिश्य
सर्वांग वेष्टेन वस्त्र रूपेण स्मर्यते। यम स्मृति सर्ववेष्टेन रूप प्रमाणम न वेति संदेयः तथा अष्टका कर्तव्या इति स्मृति वाक्य प्रमाणम भवति। अतएव स्मृति धर्मे प्रमाणम तद्वदेव ओदंबरी सर्वावेष्टितव्या इति प्रमाणम अस्तु इति पूर्व पक्षः। अतएव साक्षात् श्रुति अस्या स्मृते विरोधम करति। श्रुति स्मृति विरोधम करति। कश्चन तत्र विरोधा प्रमाणम स्मृति वाक्य। स्मृति वाक्य भवति अष्टका कर्तव्यः न करति। वेष्टितव्य इति श्रुति यत्र विरोध करति स्मृति वाक्य। किमर्थम् इत्युक्ते न ओदुम्बरी स्पृशमेव गायति इति नियमः अस्ति, न तु सर्ववेष्टना। औदुम्बर्याः स्पर्शं कर्तुं न शक्यते। अतएव श्रुति स्मृति विरोधे श्रुति एव गरीयसी। पुनश्च अपरः यदा वयम् एतस्मिन् तो विरोधा धर्म गरीयसी पुनः विरोधाधिकरणं भाव यथा तुल्यबल विरोधेन विकल्प व्यवस्था भवति। अतएव इदानीं यदि वयं भवन्तः सर्वे जानन्ति कि धर्मस्य विभाग मुख्यतः द्विविधः यथा श्रौत धर्मः स्मार्त धर्मः चेति। श्रौत धर्मः स्मार्त धर्मः चेति। श्रौत धर्मः त्रिविधम् सोमजागः पशुजागः। तो वैदिक जाग विषयाणाम् आलोचना भवति, परन्तु अस्माकं स्मार्त धर्म धर्मशास्त्रे स्मार्त धर्म एव षड्विधं भवति। यथा धर्म, गुण धर्म, निमित्त धर्म, साधारण धर्म इति षड्विध स्मार्त धर्म। महाभारत मतानुसारमपि धर्मस्य धर्मपि त्रिविध। वेद प्रतिपादित धर्मः, स्मृति प्रतिपादित धर्मः, शिष्टानां जनानां। वस्तुतः वयं यदि षड्विध स्मार्त धर्मे किंचिदेव वयं यदि धर्मः वर्णधर्मेण ब्राह्मण नित्यं मद्यं वर्जयेत् इति वर्णधर्मः। वर्णचत्वारः ब्राह्मण क्षत्रिय वैश्य शूद्राः। तत् ब्राह्मण क्षत्रिय वैश्याः सामान्येन धर्म अर्थ अध्ययनेन यजनं दानमिति कर्मत्रयं कुर्वन्ति। जीविकार्थं च कर्माणि तेषां पृथक् पृथक् कल्प्यन्ते। यथा अध्यापन याजन प्रतिग्रही ब्राह्मणो जीवेत्, क्षत्रियो युद्धार्जनेन प्रजापालनेन च जीवेत्, कृषि गोरक्षा वाणिज्यादीनां वैश्यो जीवेत्, शूद्रस्तु ब्राह्मणादिजातीनां सेवा एव द्विजाति शुश्रूषेव। अतएव वर्णधर्म आश्रम धर्म इति कथनेन आश्रम धर्म पदेन उच्यते। अस्माकं श्रुति वदति आयुः समग्र आयु चतुर्धा विभज्यते। प्रत्येकम आयु प्रथम भागे यथा ब्रह्मचारी, द्वितीय भागे गृहस्थ, तृतीय भागे वानप्रस्थ, चतुर्थ भागे सन्यास। एवं प्रकारेण तत्र यदा गर्भाष्टमे उपनयन संस्कार द्विज गुरुगृहे तत्र धर्मशास्त्र पुराणादीनां समाप्य वेदं वेदौ वेदान् वा यथाशक्ति अधीत्य गुरवे यथा विलसं वस्तु दक्षिणारूपेण दत्त्वा तेन अनुमतः स्नायात्। तदा स्नातको भूत्वा गृहस्थम् एव
तत्र अनन्य पूर्विकांकांताम असपिंडम मनोन्नेन आह्लादिकारिणी यबीयसी कन्याम उद्बाह्य पंचविंशति वर्षारभ्य 50 वर्षाणि यावत् गृहस्थो भूत्वा पंच महायज्ञान् यथा विधि निर्वित्य कृतबल परिश्रांत आत्मनो लोलित चर्म गलित नखदंतान् पलित केशान् स्वपत्न्यपत्य मुखचावलोक्य पत्नी सनाथोऽथवा तां पुत्रे निवेश्य वनं व्रजेत् एवं वने कृतफल मूलाहार तत्र व्रते वैख्यान सन्यासी भूत्वा सर्वत्र समदृष्ट रूपेण भूतस्वयं प्रदाय सर्वकाम विनिर्मुक्त ऋणत्रयं परिशुद्ध्यात्म विद्यानुसारेण तत्र कालान् ग्रंथाध्ययन पूर्वकं कालान् त्यक्त्वा प्रतीक्षयाम ऐशान्यम आदि से एकमुखो मार्गेण अपतन् आगच्छेत् मरणात् मुक्षी लभ्यते इति स्मृति शास्त्रानुसारेण आश्रम चतुष्टयस्य धर्मः प्रतिपादितः। एवं प्रकारेण भवन्तः सर्वे जानन्ति तथा वर्ण धर्म आश्रम धर्म वर्णाश्रम धर्म गुण धर्म इति कथनेन राजधर्मः अभिषेकादि गुणयुक्तस्य राज्ञ प्रजापालनं परमो धर्मः। यदि वयं तत्र धर्मशास्त्रं नियमानुसारेण को धर्म सर्वश्रेष्ठ धर्म इति वयं यदि चर्चा कुर्मः तर्हि अहं कथयामि प्रायतः राजधर्म सर्वश्रेष्ठ इति उच्यते। राजधर्म एव सर्वश्रेष्ठ। पुनश्च षड्विध स्मार्त धर्मेषु गुणधर्म अनन्तरं निमित्त धर्म आगच्छति। निमित्त धर्म नाम किं? प्रायश्चित्तम् इति उच्यते। निमित्त नाम पापं तदुद्दिश्य कर्मं तदेव धर्मत्वेन अवगम्यते। विहित अकरण प्रतिसिद्ध सेव निमित्तं प्रायश्चित्तम् इति निमित्त धर्म अंतर्भुक्तम्। तर्हि साधारण धर्म कथं किं भवति? न मा हिंस्यात् सर्वभूतानि इत्यादि आचंडाल ब्राह्मणं साधारण धर्म। आचंडाल ब्राह्मण पर्यन्तं साधारण धर्म अहिंसा परमो धर्म इत्यत्र साधारण धर्म उच्यते। सर्वेषां कृते मा हिंस्यात् सर्वभूतानि इति आचंडाल ब्राह्मण साधारण धर्म। एवं प्रकारेण यदि वयं तत्र सामान्य यदि दशकं लक्षणं भवन्तः सर्वे जानन्ति। धृति क्षमा दमो स्थेयं शौचम इंद्रिय निग्रह धी विद्या सत्यम क्रोधो दशकं धर्म लक्षणम्। तर्हि धृत्यादीनाम् आचंडाल ब्राह्मणादीनां साधारणत्वेन धर्मत्वेन प्रतिपाद्यते। नायं धर्मो वर्ण विशेषस्य आश्रम विशेषस्य कृते उपदिष्ट अपितु सामान्येन वर्णाश्रम निर्विशेषेण सर्वसाधारण धर्म रूपेण समुद्घोषितः। एवं प्रकारेण धर्म शब्दस्य स्मार्त धर्म अस्मिन् विषये विज्ञानेश्वरेण प्रतिपादितः। धर्म प्रतिपादकं शास्त्रं धर्मशास्त्रम्। यस्मिन् शास्त्रे धर्म विषयक आलोचना वर्तते। किम अकर्तव्यं किम करणीयं किम न करणीयं तदेव भवति धर्मशास्त्रम्। अस्माकं धर्मशास्त्रस्य उद्भवः सर्वेपि जानन्ति। यथा वयं तत्र धर्मस्य यदा वेदस्य षडङ्गानि विद्यन्ते तत्तेषु षडङ्गेषु कल्पभाग एव। तत्र कल्प सूत्रं चतुर्विधं भवति। तत्र श्रौतसूत्रं शूल्यसूत्रं गृह्यसूत्रं धर्मसूत्रम् इत्यत्र। तत्र धर्मसूत्रमेव अस्माकं धर्मशास्त्रस्य उद्भवः भवति। अतएव धर्मशास्त्रस्य उद्भव विषये पुनश्च धर्मस्य यदा वयं चर्चा कुर्मः धर्मशास्त्र साहित्यमिदं स्मृति सूत्र भाष्य निबंध वेदेन चतुर्धा विभज्यते।
यथा स्मृति साहित्यम भाष्य श्रुतिस्तु वेद विज्ञेय धर्मशास्त्रम तु वही स्मृति पुनश्च सूत्रम नाम संक्षिप्तीकरण अल्पाक्षरम संदिग्धम सारवत् विश्वतो मुखम अस्तोभमनद्यम च सूत्रम सूत्र विदु भवन्तः सर्वे जानन्ति सूत्रं नाम शोचनमिति केचित् कथयन्ति। अतएव यथा वेदान्ते ब्रह्म सूत्रं भवति, सांख्ये सूत्रं भवति, पूर्वमीमांसायां जैमिनी सूत्रं भवति, न्याये यथा वैशेषिक सूत्रं न्याय सूत्रं, व्याकरणे पाणिनि सूत्रं, साहित्ये भरतनाट्य सूत्रं, तथापि अस्माकं वेदांगेषु जह कल्पभाग सोऽपि सूत्रमय आसीत्। अतः अस्माकं धर्मशास्त्रपि गौतम धर्मसूत्रं सूत्रेषु गौतम धर्मसूत्रम् अपि अस्ति। तर्हि मानव धर्मसूत्राणि प्रमुखानि भवन्ति, यथा हरित धर्मसूत्रं, वसिष्ठ धर्मसूत्रं, आपस्तम्भ धर्मसूत्रम्, एवं प्रकारेण सूत्रेषु अस्माकं गौतम धर्मसूत्रं सर्वप्राचीनतमं सर्वश्रेष्ठतमं भवति। पुनः स्मृतिषु यथा सर्वप्राचीनं मनुस्मृति भवति, सूत्रेषु सर्वप्राचीनं गौतम धर्मसूत्रं भवति। पुनश्च निबंध साहित्य अस्य शास्त्रान्तरेषु अस्य शास्त्रस्य वैशिष्ट्यं भवति किम्? यथा षट्सु वेदांगेषु कल्पत्वेन स्वीकृत्य स्य अंगस्य चतुःप्रकारेषु कल्पितेषु धर्मसूत्रत्वेन उच्यते। अतएव अस्यैव शास्त्रस्य स्मृति अपेक्षया विषयगत भेद रहितपि रचना शैलीगत भेद दर्शनात् संज्ञा भेदः परिकल्पितः। अतएव धर्मशास्त्र साहित्यस्य यदि मुख्यतः त्रिधा विभाजयन्ते स्मृति साहित्यम, सूत्र साहित्यम, निबंध साहित्यम। अतएव एतेषु पुनः स्मृति साहित्य सूत्र साहित्योः मध्ये पौर्वापर्य निर्णयं विवन्दते इति विद्वांसः। यथा प्रथमं धर्मसूत्रकारः महर्षि गौतमः शूद्रावेदी पतत्य त्रेरुत उतत्तथ्य तनयस्य चेति मनुना उतत्य पुत्रत्वेन परंपरायाः गौतमस्य नाम तत्र नामांतर अपेक्षा तस्य प्राचीनत्वम् इति केषाञ्चित् आधुनिकानां पक्षः। तर्हि गौतम धर्मसूत्रे त्रिनेत्यानि प्रथम्यानि निर्दिश्यानि मनुरिति प्रथम स्मृतिकारेषु मनुः तत्र नामः सिद्धान्तम्। अतः तस्य एव स्मृतेः कुतः प्रमाणं प्राधान्यमेव वेदार्थ उपनिबद्ध इति ब्रूमः। वेदार्थ उपनिबद्धत्वात् प्राधान्यं हि मनोः स्मृतं मन्वर्थ विपरीताया सा स्मृति न प्रशस्यते। अतः वेदार्थ स्मरणं पूर्वं रचितत्वात् मन्वादीनां स्मृतित्वं न तु तत्त्वविरोधानाम् इति। एतादृशी या स्मृतिः तस्याः प्रामाण्यं विचार्यते। यद्यपि धर्म अर्थ काम मुख्य चत्वारः पुरुषार्थाः स्मृता एव विवेचिताः, तथापि तेषु पुरुषार्थेषु धर्म एव प्राधान्यम्। तत्र धर्म एव प्राधान्यम् इति धर्ममूलत्वात् धर्म प्रतिपादकं शास्त्रस्य धर्मशास्त्रमिति स्मृतिरिति संज्ञा इति उच्यते। अतएव धर्म जिज्ञासमानानां प्रमाणं परमं श्रुतिः इति मनुवचनात् वेदो धर्ममूलम् इति गौतम वचनं श्रुतिरेव केवलं धर्मे प्रमाणमिति उच्यते। अतएव श्रुति स्मृति सदाचारः स्वस्य च प्रियमात्मने सम्यक् संकल्पजो काम धर्ममूलम् इदं स्मृतम्। महर्षि याज्ञवल्क्येन स्पष्टतया प्रतिपादितम्। परम प्रमाणं श्रुतिः परंपरायाः स्मृतेः प्रामाण्यम्
गन्तव्यम्। एवं प्रकारेण तत्रैव यदि शास्त्रान्तरेषु धर्मशास्त्रस्य वैशिष्ट्यं वयं चर्चा कुर्मः तर्हि तदेव एव विरोधाधिकरणेन श्रुतिवाक्य स्मृतिवाक्य प्रमाणं भवति, श्रुतिवाक्य अपि प्रमाणं भवति। तर्हि श्रुति स्मृतियोर्मध्ये श्रुति एव गरीयसीति सिद्धान्त। व्याकरणशास्त्रे भगवतः पतञ्जलिनः मीडचो इत्यान्तं पराः इति सूत्रस्य भाष्यं कुर्वतः नैवेश्वराज्ञापयति नापि धर्मसूत्रकाराः पठन्त्योपवादरि उत्सर्गाः वाद्यन्ताः इत्यादीनां धर्मसूत्राणां प्रामाण्यं स्वीकुर्वतः तद्भिन्नानां स्मृतीनां प्रामाण्यम् अङ्गीकृतमेव। पुनश्च पृथौ चतुर्भुग पदं प्रयुक्तं तस्मात् धर्म अर्थ काम मोक्षाः बुध्यन्ते तत्र धर्मशास्त्रं पूर्वमीमांसापि महर्षि जैमिनिना प्रणीतम्। मनुजाज्ञवल्क्य प्रणीतं स्मृतिशास्त्रम् इति टीकायां वदतः छल्लिककरणेन स्मृतिशास्त्रस्य प्रामाण्यं स्वीकृतम्। रघुवंशस्य तृतीय सर्गे कालिदासेन श्रुतिरेव अर्थः स्मृतिरन्वगच्छ इत्यादीनां स्मृतेः प्रामाण्यं स्वीकृतमेव। ज्योतिषशास्त्रपि जोगमान प्रसंगे मनुस्मृत उक्त जोगमानाम् आश्रित्य गणानां प्रवृत्तेः स्मृतिशास्त्रस्य प्रामाण्यं तत्रापि अङ्गीकृतम्। पुराणेषु बहुषु स्थलेषु व्रत विधान प्रसंगे स्मृति उदाहरणानि प्राचुर्येण प्राप्यन्ते, अतः तत्रापि स्मृतेः प्रामाण्यम् अपि उपगतम्। कौटिल्यार्थशास्त्रेऽपि व्यवस्थितार्थं मर्यादाः कृतवर्णाश्रमस्थितः त्रया च रक्षितो लोकः प्रसीदति न सीदति इत्यादीनां वर्णाश्रम धर्मस्य प्रशंसया स्मृति प्रामाण्यं विष्णुगुप्तेन स्वीकृतं मन्यते। अतेऽपि संगीत शास्त्र अपि स्मृते प्रामाण्यं प्रतिपादितम्। एवं प्रकारेण शास्त्रेषु धर्मशास्त्रस्य प्रामाण्यं द्रष्टव्यम्। एतवतः श्रुत्यादीनां शास्त्र प्रमाण प्रमितस्य धर्मशास्त्रस्य वैशिष्ट्यं प्रमाणितम् अपि दृश्यते। पुनः यदि वयं धर्मशास्त्र जतो धर्म ततो जय इति कथनेन अस्माकं कुलपतिचराः आचार्याः हरेकृष्ण सत्पति महाभागाः ते उक्तवन्तः सत्यम् इति कथनेन सत्यं वदं धर्मं चरः इति तेषां मतमनुसारं वयं यदि सत्यं वदामः तर्हि अवश्यमेव अस्माकं धर्म एव अवश्यम् आगच्छति। पुनः धर्मो रक्षति रक्षितः धर्मेण हीना पशुभिः समानः। तर्हि यद्य यस्य वर्षे धर्म नास्ति सः पशुतुल्य एव भवति। पुनश्च धर्मो रक्षति रक्षितः धर्मेण हीना पशुभिः समानः। आचार परमो धर्म आचार प्रभवो धर्मः। एवं प्रकारेण धर्मशास्त्रे तत्र लक्षणं प्रमाणं शास्त्रयन्त्रेषु धर्मशास्त्रस्य वैशिष्ट्यं भवति। धर्मशास्त्र मुख्यतः आचार व्यवहार प्रायश्चित इति भेदेन त्रय अध्यायाः दृश्यते। एतेषु त्रिषु अध्यायेषु वयं यदि आचरणं सम्यक् न कुर्मः, नियमपालनं कर्तव्यं यदि वयं सम्यक् न कुर्मः तर्हि धर्म न भवति, धर्म न आगच्छति। अतएव प्रथम अध्याय भवति आचार अध्याय। अपरः अध्याय भवति व्यवहार अध्याय भवति। व्यवहार अत्र किं भवति न व्यवहार धर्मशास्त्र दृष्ट्वा व्यवहार अत्र कथनेन मकोदमा इति उच्यते। मकोदमा इति कथनेन व्यवहारस्य अत्र पार्सी भाषायां मकोदमा इति उच्यते, आंग्लो भाषायां केस इति शब्देन व्यवहार दृश्यते। अतएव अत्र आचार प्रथम अध्याय भवति, पुनश्च अपर अध्याय द्वितीय अध्याय भवति व्यवहार।
वयं यदि आचार सम्यक् न कुर्मः, यदि आचार नियम पालन कर्तव्यं वयं न कुर्मः तर्हि वय अवश्यमेव दण्डम् अस्माकं कृते अवश्यमेव भवति। तदेव दण्ड व्यवस्थाः व्यवहार अध्याये आगच्छति। वयं यदि सम्यक् कर्म न कुर्मः तर्हि अवश्यमेव दण्डम् आगच्छति। अतएव अस्माकं भारतवर्षे यानि विवाद पदानि सन्ति अस्माकं ऋषिभिः तत्र प्रतिपादितम् अस्माकं समग्र भारत वर्षे पृथिव्याम् 18 विवाद पदानि सन्ति। 18 विवाद पदानि व्यवहार अध्याये दृश्यते। यथा तेषामद्यं ऋणादानं निक्षेप स्वामी विक्रेय तंभूय च समुत्थानं दतस्यान अपकर्मश्च वेतनश्चैवादानं संविदश्च व्यतिक्रम क्रय विक्रनुसाय विवाद स्वामी पाळय सीमा विवाद धर्मश्च पारुष्य दण्डवाचिकः स्थेयं च शासनश्चैव स्त्री संग्रहणमेव च स्त्री पुंसंग्रह द्युतमायैव च पदान्यष्टादशतानि व्यवहार स्थिताभिः। तत्र व्यवहार अत्र धर्मशास्त्रे व्यवहार इति कथनेन यदा विवाद आगच्छति, विवाद कदा आगच्छति, विवाद कः करोति, यदा विवाद वादी प्रतिवादी उभयोर्मध्ये यदा विवाद भवति तदा व्यवहार आगच्छति। यदि विवाद नास्ति तर्हि व्यवहार अपि न भवति। व्यवहार कः करोति, व्यवहारं पश्यत् विद्वद्भिः सह तत्र व्यवहार नृपः पश्यत् राज्ञः। अतएव व्यवहार यदा क्रियते तर्हि तदा कस्मिन् समये व्यवहार भवति, व्यवहार यदा भवति तर्हि कथमेव व्यवहार भवति तस्मिन् विषये अपि अस्माकं धर्मशास्त्रकारः तत्र प्रतिपादितम्। मुख्यतः अस्मिन् विषये अपि किञ्चित् कथयामि। यदा व्यवहार यदा आगच्छति तर्हि अस्माकं धर्मशास्त्र दृष्ट्वा वादी प्रतिवादी उभयोर्मध्ये यदा विवाद भवति तदा व्यवहार आगच्छति। व्यवहार नाम प्रायतः सर्वे अत्र केचन धर्मशास्त्रज्ञाः केचन अस्मिन् पटले सन्ति, ते अपि जानन्ति जे अस्माकं व्यवहारे कीदृशः एव तत्र यत्र व्यवहारस्य स्थानम् अवश्यम्, यदि व्यवहार न क्रियते तर्हि सज्जनानां कृते तत्र कथमेव तत्र दुष्टजनानां कृते कथमेव दण्डदेयं, शिष्टजनानां कथमेव पालनं कुर्मः। अतएव प्रजा सुखे सुखं राज्ञं प्रजानां हितं स्थितं नात्म प्रियं हितं राज्ञः प्रजानां तु प्रियं हितम्। अतएव एवं प्रकारेण व्यवहार विषये बहूनि विषयानि सन्ति। तत्र अस्मिन् दिने वयं तत्र सम्प्रति अस्मिन् विषये न वक्तुं शक्नुमः। अन्यस्मिन् दिने यदा समय आगच्छति समय भवति भविष्यति तदा अस्मिन् विषये चर्चा कुर्मः। पुनः एवं प्रकारेण व्यवहारस्य पादचतुष्टयमपि भवति। भाषा उत्तर क्रिया साध्य सिद्धि। व्यवहार यदा वयं कुर्मः तत्र भाषा चतुष्टय माध्यमेन तत्र व्यवहारस्य पाद चतुष्टय माध्यमेन व्यवहार अपि तत्र कुर्मः। एवं प्रकारेण अंतिम भवति धर्मशास्त्रस्य अंतिम भवति प्रायश्चित अध्याय। प्रायश्चित अध्याये पश्यतु, प्रथम भवति आचार अध्याय नियमः, पुनः मध्यम द्वितीय अध्याय भवति दंड व्यवस्था, अंतिम दंड व्यवस्था अनन्तरं प्रायश्चित अध्याय। प्रायश्चितस्य अवश्यमेव प्रायश्चितस्य करणीयमित्यत्र केचन यदि वयं पश्यामः केचन ऋषिभिः कथयन्ति यदि प्रायश्चित करणेन पापक्षय भवति वा, कथं दृश्यते वयं अमुकः
कर्म अशुभ कर्म कृतवान् तर्हि अमुक कर्म करणेन अमुक एव प्रायश्चितं कर्तव्यम् इत्यत्र। तर्हि प्रायश्चितकरणेन पापक्षय भवति वा इति न, तर्हि प्रायश्चितं कुर्यात् इति महर्षि गौतमेन प्रतिपादितं। प्रायश्चित कुर्यात्, प्रायश्चितकरणेन तत्र स्वकीय आत्मनः शरीरं शुद्धि भवति। अतः तदर्थमेव यद्यपि प्रायश्चितं वयं पश्यामः न केवलं धर्मशास्त्र दृश्यते, तैत्तरीय संहितामपि प्रायश्चित शब्दस्य अर्थ बारंबार पठ्यते। एवं वही प्रजायति सर्वं करोति, जो अश्वमेधेन यदते सर्वमेव भवति सर्वस्य एषा प्रायश्चितं सर्वस्य भेदम् इत्यत्र अस्मिन् वाक्ये प्रायश्चित एव दृश्यते। तैत्तरीय संहितायामपि प्रायश्चित शब्द अपि व्यवहार दृश्यते। एवं प्रकारेण प्रायश्चित्तः, प्राययुक्तचित्तः प्रायश्चित्तः, प्रायश्चित्तम् इति शब्दं मुररीकृत्य प्रायश्चित शब्दः प्रवृतः। कथं प्रवृतः? न प्राय इति कथनेन तपः पापं विनाशः, प्राय इति कथनेन तपः पापं विनाशः, चित्त इति कथनेन शोधनं संधानं निश्चयः इति अस्य अर्थः। तदर्थम् अस्मिन् प्रसंगे तत्र अंगिरा उक्तं यत् प्रायो नाम तपः प्रोक्तं चित्त निश्चय उच्यते, तप निश्चय संयोगात् प्रायश्चितम् इति स्मृतम्। अतएव प्रायश्चितं येन सामान्येन पापक्षय भवति इति कर्म विश्वास जायते तत्कर्म प्रायश्चितम् इति उच्यते। अतएव प्रायश्चितमेव अवश्यं कर्तव्यम्। तत्र प्रायश्चित भवन्तः सर्वे जानन्ति, प्रायश्चितं तु सर्वेषां कृते अवश्यमेव करणीयम्। पुनः यदा प्रायश्चितम् अध्याय वयं प्रायश्चित विषये पठामः तर्हि पंच महापाप तत्र आगच्छति। ब्रह्महत्या, सुरापान, सुवर्णस्तेय, गुरुतल्पग, संसर्गः, पंच महापातकानि। पंच महापातकानि सन्ति। ब्रह्महत्या कृते कीदृश एव प्रायश्चित कर्तव्यम्, सुरापान जः करोति तस्य कृते कीदृश एव प्रायश्चितम्, जः गुरुतल्पगः सुवर्णस्तेयं सुवर्णचौरः चौर्यं कार्यं करोति तस्य कृते कथमेव प्रायश्चितं भवति। पुनः इदानीमेव तत्र न वक्तुं शक्यते। एवं प्रकारेण प्रायश्चितस्य पापक्षयत्वं भवति। तर्हि धर्मशास्त्रस्य अध्ययनम् अस्माकं परम कर्तव्यं भवति। वयं सदाचार भवामः, शिष्टाचार भवामः, अनुशासनं कर्तव्यं, संस्कार कथं कर्तव्यं, नियम विधि पालनं। यदि धर्मशास्त्रं वयं पठामः एतादृश अवश्यमेव वयं समाजे अवश्यमेव धर्म रक्षति रक्षित इति कथनेन। तर्हि धर्मं वयं यदि धर्म रक्षा कुर्मः तर्हि अवश्यमेव धर्मं सारम् इदं जगत्। धर्म विश्वस्य जगतः प्रतिष्ठा, लोके धर्मिष्ठं प्रजा उपसर्वन्ति। एवं प्रकारेण धर्मेण यदि धर्म वयं धर्म पालन न कुर्मः तर्हि धर्मेण हीना पशुभिः समानम्। तर्हि अतः सर्वेषां व्यासश्री परिवार सर्वेषां कृते समेषां कृते पुनरेकवारं सश्रद्धं सविनयं प्रणमाञ्जलि अर्पयामि। जयतु भारतं, जयतु संस्कृतं, वन्दे उत्कलजननी। अस्तु, व्यासश्री परिवार पक्षतः भवतां कृते पुनः एकवारम् अहं स्वागतं करोमि, अभिनन्दनं च करोमि। यतोहि अद्य भवन्तः अस्माकम् आमन्त्रणं स्वीकृत्य धर्म
जतो धर्म ततो जयः इति विषयमत्र उपस्थापितवन्तः। यदि धर्मो नास्ति तर्हि जयो नास्ति, अर्थात जयं प्रति धर्म एव कारणम् एवं भवद्भिः अत्र प्रतिपादितम्। अपौरुषेय वेदः भवति भारतीय धर्मस्य मूल कारणम्। पुनश्च भवन्तः अत्र प्रतिपादितवन्तः किं नाम धर्मशास्त्रम्। अस्मिन् विषये कुलमणि शर्मणा किं प्रतिपादितम्, पुनश्च किशोरचन्द्र महापात्र महोदयैः किं प्रतिपादितं किं नाम धर्मशास्त्रम्, अस्मिन् विषये तेषां मतम् अत्र भवन्तः उपस्थापितवन्तः। पुनश्च तत्र धर्मशास्त्र अध्ययनार्थं किम् आवश्यकम्, यथा व्याकरणार्थं सूत्रज्ञानम् आवश्यकम्, साहित्यशास्त्रार्थं तत्र रसज्ञानस्य अपेक्षा वर्तते, दर्शनं प्रति तत्र प्रमाणादीनां प्रमाणप्रमेयादीनां ज्ञानम् अपेक्षते, तथैव धर्मशास्त्रं प्रति तत्र वेद विषयकं ज्ञानं तत्र अपेक्षते। तत्र श्रुतिस्तु वेदविज्ञेयो धर्मशास्त्रं तु वै स्मृतिः। अस्मिन् प्रसंगे वेद अपि च धर्मशास्त्रयोर्मध्ये कः भेदः, अस्मिन् विषये भवन्तः अत्र उपस्थापितवन्तः। धर्मशास्त्रस्य धर्म शब्दस्य लिंग विषये अपि भवन्तः अत्र उपस्थापितवन्तः। कदाचित् पुंलिंगेन कदाचित् नपुंसकलिंगेन कथं धर्म शब्दस्य प्रयोगः भवति। पुनश्च ऋग्वेदे धर्म शब्दस्य अर्थः नियम व्यवस्था, अमरकोशे पुण्यम, तत्र शास्त्र विहित कर्म धर्म इति उच्यते। यथा भवन्तः उक्तवन्तः अस्माकं शास्त्रे प्रतिपादितमस्ति अहिंसा परमो धर्म। पुनश्च धर्म शब्दस्य अर्थ प्रतिपादनावसरे भवन्तः धर्म शब्दस्य अर्थ कर्तव्यम्, अनुशासनम्, अधिकारः इति अपि धर्म शब्दस्य अर्थः भवितुम् अर्हति इति भवन्तः उक्तवन्तः। धर्मस्य लक्षणं विषये तत्र मनुसंहितायां किं कथितमस्ति, विद्वद्भिः सवितं सद्भिः नित्यम् अद्वेषरागिभिः हृदयेन अभ्युपज्ञात जो धर्म तन्निबोधत। पुनश्च वेदोऽखिल धर्ममूलम्, अस्मिन् विषये अपि अत्र भवन्तः आलोचितवन्तः। गौतमः धर्मस्य किं लक्षणं वदति अस्मिन् प्रसंगे, ओम वेदो धर्ममूलम् तद्विदांस स्मृतिशीले, कथं तत्र गौतमीय धर्मशास्त्रे एतत् प्रतिपादितमस्ति अत्र भवन्तः उपस्थापितवन्तः। पुनश्च धर्मस्य प्रमाणं, जतो धर्म विषये तत्र कणादस्य मतं जतो हृदय निःश्रेयस सिद्धि स धर्म। पुनश्च चोदना लक्षणोऽर्थ धर्म, कथं जैमिनिना प्रतिपादितं धर्मस्य लक्षणं। श्रुति स्मृति सदाचार भवति कथं धर्मस्य प्रमाणं। पुनश्च आत्मनतुष्टिरेव च, आत्मतुष्टि भवति धर्मस्य प्रमाणम्, अस्मिन् विषये अत्र भवन्तः सम्यक् प्रतिपादितवन्तः। प्रसंगेऽस्मिन् यदा द्वयोः धर्मशास्त्रयोर्मध्ये विरोधः भवति तदा जायते विकल्पः। यथा उदिते जुहति तत्र अनुदिते जुहति, अस्मिन् प्रसंगे भवन्तः विकल्प व्यवस्थायां कथं धर्मशास्त्रं विश्वसिति, अस्मिन् विषये भवन्तः अत्र प्रतिपादितवन्तः। तत्र धर्म द्विविध, तत्र श्रौत धर्म, स्मार्त धर्म, अस्मिन् विषये भवन्तः सम्यक् आलोचितवन्तः। तत्र स्मार्त धर्म षड्विध, धर्मः षड्विधः, अस्मिन् विषये भवन्तः सम्यक् आलोच्य तत्र धर्मशास्त्रस्य जहाँ शाखाः सन्ति तत्र कथं प्रायश्चित्तः कथं कर्तव्य, अस्मिन् विषये अपि भवन्तः सम्यक् आलोचितवन्तः। मन्ये अत्र ये सर्वे अस्माकं शोधछात्राः सन्ति, मार्गनिर्देशकाः सन्ति, तेषां महान् उपकारः भविष्यति। भवन्तः अस्माकम् आमन्त्रणं स्वीकृत्य अत्र आगत्य धर्मम् आधारीकृत्य एतत् सर्वम् उपस्थापितवन्तः इति हेतोः व्यासश्री परिवारपक्षतः पुनः एकवारं भवतां कृते अहं साधुवादं कृतज्ञतां विनिवेदयामि। येषाम् उपस्थितिः अस्य कार्यक्रमस्य सफलतायां हेतुः भवति ते भवन्ति सर्वे अस्माकं विद्वांसः, ते भवन्ति सर्वे अत्र विद्वांसः। अत्र अस्माकं बहवः शोधछात्राः अद्य समुपस्थिताः सन्ति, अपि च मार्गनिर्देशकाः सन्ति, आचार्याः अत्र श्री ललिताराणी महोदया उपस्थिताः सन्ति,
अत्र डॉक्टर सुनेली देई महोदया गंगाधर मेहर विश्वविद्यालयतः, बद्री नारायण पुजारी, डॉक्टर प्रकाश चंद्र मिश्र महोदयाः ये भवन्ति श्री जगन्नाथ संस्कृत विश्वविद्यालयस्य धर्मशास्त्र विभागस्य आचार्याः, पूर्णमासी देवी, डॉक्टर रमेश चंद्र दास महोदयाः, गतिकृष्ण पाणिग्राही महोदयाः, जी.एस. चौधरी महोदयाः पाटलिपुत्रतः, इंदिरा कृष्ण कुमार भवन्ति तत्र केरलतः, कामाक्षी चन्नेल, अपि च लक्ष्मी चंदन विश्वाल, नम्रता डोरा, नारायण नंबूदरी केरलतः, परमेश्वर दास, प्रोफेसर चक्रधर बेहरा भवन्ति, वर्षीयांशः विद्वांसः पाण्डिचेरी विश्वविद्यालयात्, पूर्णचंद्र उपाध्याय महोदयः, मातृकल्पः सावित्री सत्पथी महोदयः, पुनश्च अत्र अस्य कार्यक्रमस्य निर्देशकाः उमाकान्त पण्डा महोदयः उपस्थिताः सन्ति। अत्र उपस्थितेभ्यः सर्वेभ्यः अहं व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां धन्यवादं च विज्ञापयामि। इदानीम् अहम् अनुरुन्धे आगामिनि भानुवासरे यदि कः कार्यक्रमः भविष्यति, यदि अस्मिन् विषये कापि सूचना वर्तते तर्हि इदानीम् अहम् अनुरोधं करोमि, उपस्थापयिष्यन्ति अस्माकं समन्वयक महोदय आचार्य। धन्यवादाः प्रशांत कुमार माला महोदयाः। आगामिनि भानुवासरे वयं सर्वे नेपाल काठमाण्डु मध्ये स्थास्यामः। एतदर्थं कार्यक्रमस्तु स्थिरीकृतः अस्ति। अस्माकं भूगोलपरिचय इति विषयमुदीकृत्य एव वस्तुविज्ञानस्य चर्चा भविष्यति। नीलमाधव दास महोदयाः एव करिष्यन्ति। पश्यामः तत्र यदि संयोजने काचित् असुविधा स्यात् तर्हि गतिकृष्ण प्रमुखाः सन्ति, ते एव परिचालयिष्यन्ति। अत्र अहं सर्वं साधयामि। तत्र वयमपि वाट्सप् मध्ये तु योगदाने असम्भवं न स्यात्, नेट् मध्ये का समस्या भविष्यति पश्यामः। अस्तु तर्हि इदानीं अस्माकम् अनिल कुमार दास वस्तुतः कारणमेव सम्यक्तया उपस्थापितवान्। धर्मस्य किं स्वरूपम्? यदा धर्मस्वरूप ज्ञानं भविष्यति तदा तु तेन वयं गमिष्यामः। अवश्यमेव जयः स्यात्। कदाचित् धर्मेण अस्मि अतः मम कार्यसिद्धिर्न भविष्यति एतादृशी स्थितिः न स्यात् इत्येव भारतीय ज्ञानपरम्परा। अस्य व्याख्यानस्य मूलम् उद्देश्यं धर्मेण सर्वं सिद्ध्यति। अस्तु, शान्तिपाठस्य कालः समागतः। पण्डा महोदयाः अस्माकं सन्ति। उमाकान्त पण्डा महोदय एव इदानीं सम्प्रार्थ्यन्ते शान्तिमन्त्रम् उपस्थापयितुम्। ओम परमात्मने नमः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम देहो शांति, अंतरिक्षं शांति, पृथिवी शांति, रापः शांति, ओषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्म शांति, सर्वं शांति, शांतिरेव शांति, सामा शांतिरेधि। ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। तो सर्वे अनम्यूट कुर्वन्तु। विश्व कल्याणार्थं प्रार्थनां करिष्यामः। सर्वे भवन्तु जयतु अनुसंधान जयतु व्यासश्री परिवार। नमो नमः सर्वेभ्यः। प्रियताम् आगामिनि दिवसे 10 वादने योग विज्ञानमुदीकृत्य